जिला परिषद ଆପଣ ସବୁ ଛାଡ଼ିଦେବେ ତ ଫିଜ୍ ଦେବେ। हरि ओम मंगलम भगवान विष्णु मंगलम मधुसूदन मंगल पुंडरीकाक्ष मंगल धक्के खींच रहे हो तो। यमुनाय नमः, गोदावरी नमः, यमुनश्चैव गोदावरी सरस्वती सिन्धु कावेरी कुरुक्षेत्र गङ्गा प्रभास पुष्पराजि श्री भूमि पूजनकारे गणेशाय नमः, गणपते वाहामि गणपते सुमण्डलद्रागसोः, ओं वरुणाय नमः, वरुणाय वाहामि वरुणाय सुमण्डलद्रागसोः, इन्द्रैकसदिगपालाभ्यो नमः, इन्द्रैकसदिगपालाभ्यो वाहामि इन्द्रैकसदिगपालाभ्यादि पञ्चदेवताभ्यो नमः, ओं अर्भ्यो नमो हृदयाय गं नमः, गन्धधराधरादर्शानि च कृष्णाकरीश्वरी सर्वभूतानां समहं परमेश्वराहं श्रीखण्डचन्द्रदिव्यगन्ध्यानसुमनोहरं विलेपनं सुरश्रेष्ठं चन्दनं परिगृहतं हृदाय गुरुः नमः, सिन्धुरेव प्रधाने सुधनासुभासुप्रतिमानमानासि सिन्धुराय नमो नमः। রঙিলা লেখেন করবে লেখেন পাঁচ ওভার খালি 5 ওভার। आयुर्देहि जसदेहि चं देहि त्वमेव च पौत्र पौत्रं च पौत्रं च देहि मे गणनायक। ॐ जय लक्ष्मीचिता मेघा सिन्धु सागर निभुग्ना कुक्ष समुद्रात्नेन हो नमः। इन्द्रा ईश्वरा सर्वे नारायणकार भूषिते अभीष्ट फलदा पन्तो दिक्फल पन्तो ते सदाः सर्ज समकार जीवन भोग क्रीडाः भोगे चुरे सत्वार सदा ग्राम प्रिय देवी सर्वलोक होइति सिंह सदा ग्राम प्रिय पूज्ये दीर्घामाय इंद्रामदेवताय गणपत्यादि पंचदेवताभ्यो पुष्पाञ्जलि समर्पयामि नमस्कारम्। ब्राह्मणभ्यो प्रयाणं चन्द्रे भवतु। ॐ विष्णुः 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 शुक्लाम्बरधर विष्णु शशिवर्ण चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नप्रशान्तये सुते सकलकल्याणभाजने यत्र गायते पुरुषोत्तम नित्यं प्रयाणं शरणं हरिशङ्खचक्रपदापाणि द्वारिका नीलास्तुतं गोविन्द पुण्डरीकाक्ष। काश्यप गोत्रस्य हस्य हेमं तदेव सर्वाणां ब्राह्मणैः अन्तदशा सुखदशा महादशा ख्यातध्वजन भूप्रज्ञ प्राप्त गणपत्यादि पञ्चदश पूजा परिकर श्री भूमि पूजन काले संकल्प काले भगवती विष्णु विष्णु जगते रङ्गम ज्योतिषा ज्योतिरिके तन्नमम शिव संकल्पमस्तु। शुभं भवतु शुभं भवतु शुभं भवतु। সারুন জানা। ভাঙিয়ে দিলে তখন হরি ওম হরি ওম মঙ্গলম ভজ মাধব মাধব বিষ্ণু মাধব মাধব হরি স্মরন্তি সাধব নিত্যম সর্বকার্যেষু মাধব। येन बद्धो बलिराजा दानवेन्द्रमहासुर तेन भामतिबध्नामि ଧରିଯାଅ ଫେର କାଁ ଥିଲ। ହେନ ଠୁକ ଯ ଛକେ ତ ହାୱା ଜରୁରୀ। ହାୱା ଛକଟେ ବନାବାର ଚେଷ୍ଟା କର୍ମା ତ ହାୱା କାଇଁ। ଆମେ ହଁ ଗଭର୍ଣ୍ଣମେଣ୍ଟ ପ୍ରାଇଭେଟ ହେଲା। ଇଏ ମୁଁ ଗୋଟେ ଏଇଟା କାଣା କରୁଛନ୍ତି? ରକ୍ଷା ମାତର ବସି ଯାଉଁ ଟିକେ।